चतुर्थस्कन्धः अष्टादशोऽध्यायः 18th chapter from sloka 1. मैत्रेय उवाच इत्थं पृथुम् अभिष्टूय उषा प्रस्फुरिताधरम् पुनराह अवनिर्भीता संस्तभ्य आत्मनात्मना सन्नियच्चाभिभो मन्युम् निबोधस्वावितं च मे सर्वतः सारमादत्ते यथा मधुकरो बुधः अस्मिन् लोके अथवा मुष्मिन् मुनिभिः तत्त्वदर्शिभिः दृष्टा योगा प्रयुक्ताश्च पुंसां श्रेयः प्रसिद्धये तानातिष्ठति यः सम्यक् उपायान् पूर्वदर्शितान् अवरः श्रद्धयोपेत उपेयान् विन्दते ञ्छसा तान् अनादृत्य यो विद्वान् अर्थानारभते स्वयम् तस्य व्यभिचरन्त्यर्था आरब्धाश्च पुनः पुनः पुराशिष्टा ह्योषधयः ब्रह्मणाया विशाम्पते
मया दृष्टा असद्भिरधृतव्रतैः पालितानादृता च भवद्भिर्लोकपालकैः तेरीभूतेतलोक्येऽहम् यज्ञार्थे रसम् ओषधीः नूनन्ता वीरुदक्षिणा मयि कालेन भूयसा तत्र योगेन दृष्टेन भवानादातुमर्हति मत्सङ्कल्पय मे वीर येनाहं वत्सला तव प्रोक्ष्ये क्षीरमयान् कामान् अनुरूपं च दोहनम् प्रोद्धारं च महाबाहो भूताना भूतभावना अन्नमीप्सितमूर्जस्वत् भगवान् वंशते यदि समांश कुरु मां राजन् देववृष्टं यथा पयः अपर्कावपि भद्रं ते वर्तेत मे विभो इति प्रियं हितं वाक्यम्
इव आदाय भूपतिः मत्तं कृत्वा मनुं पानौ दुहत्सकलौषधीः तथा परे च सर्वत्र सारमाददते बुधाः ततोऽन्ये च यथा कामम् विदुः पृथुभाविताम् ऋषयो दुदुहुर्देवी इन्द्रियेष्वत सप्तम मत्तं बृहस्पतिं कृत्वा पश्यच्छन्दोमयं शुचि तत्त्वा वत्सन्तु रगणा इन्द्रं सोमम् अदूदुहन् हिरण्मयेन पात्रेण वीर्यमोजो बलं पयः जल्पेया दानवा वत्सम् प्रह्लादम् असुरर्षभम् विदाय दूदुहन् क्षीरम् अयः पात्रे सुरासवम् गन्धर्वाप्सरसो धुक्षन् पात्रे पद्ममये पयः वत्सं विश्वावसुं कृत्वा गान्धर्वं मधुसौभगम् वत्सेन पितरोर्यम्ना सव्यं क्षीरा
मधुक्षुत आमपात्रे महाभागाः श्रद्धया श्राद्धदेवताः प्रकल्प्य वत्सं कपिलम् सिद्धा संकल्पनामयीम् सिद्धिं नभसि विद्यां च एष विद्याधरादयः अन्ये च मायिनो मायाम् अन्तर्धानाद्भुतात्मनाम् वयं प्रकल्प्य वत्सं ते धारणामयी यक्ष रक्षांसि भूतानि पिशिताशनाः रूपेश वत्सादुजुः कपाले क्षतजासवम् तथा योदन्तशूकाः सर्पानागाश्च तक्षकम् विधाय वत्सं दुदुहुः तिलपात्रे विशम्पयः पशवो यवसं क्षीरम् वत्सं कृत्वा च गोवृषम् अरण्यपात्रे चादुक्षते मृगेन्द्रेण च दंश्रिणः सव्यादा प्राणिनः क्रव्यम् विदुः स्वे कलेवरे
वत्स विहगाः चरं चाचरनेव च वटवत्स वनस्पतयः पृथग्रसमयं पयः हृदयो हिमवद्वत्सा नानाधातुं स्वसानुषु सर्वे स्वमुख्यवत्सेन स्वे स्वे पात्रे पृथक् पयः सर्वकामदुघां पृथ्वीम् सुदुः पृथुभाविताम् एवं पृथ्वादयः पृथ्वीम् अन्नादास्वन्नमात्मनः योगवत्सादिभेदेन क्षीरभेदं कुरुद्वः ततो महीपतिः प्रीतः सर्वकामदुघां पृथुः विचित्रत्वे चकारे माम् प्रेम्णादुहित्रिवत्सलः चूर्णयन् स्वधनुष्कोट्या गिरिकूटानि राजराट भूमण्डलमिदं वैन्यः प्रायश्चक्रे समं विभुः अथास्मिन् भगवान् वैन्यः प्रजानां वृत्तिदः पिता निवासान् कल्पयान् चक्रे तत्र तत्र यथार्हतः
ग्रामान् पुरः पत्तनानि दुर्गाणि विविधानि च दोषान् व्रजान् सशिविरान् आकरान् खेटखर्वटान् प्राकृतोरिह नैवैषा पुरग्रामादिकल्पना यथा सुखं वसन्ति स्म तत्र तत्र कुतो भयम्